भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः सार्धं गीर्भिर्विष्णुमतास्तुवन् ब्रह्मभवौ ऊचतुः सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिन्निहितं च सत्ये सत्यस्य सत्यमुत सत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकायनोऽसौ द्विफलस्त्रिमूलश्चतुरसः पञ्चशिफः षडात्मा सप्तत्वगष्टविटपो नवाक्षो दशच्छदी द्विखगो ह्यादिवृक्षः त्वमेक एवास्य सततप्रसूतिः स्थानं निधानं तदनुग्रहश्च त्वन्मायया संवृतचेतसस्त्वां पश्यन्ति नाना न विपश्चितो ये बिभर्षिरूपाण्यवबोध आत्मन् क्षेमाय लोकस्य चराचरस्य सत्त्वोपपन्नानि सुखावहानि सतामभद्राणि मुहुःखलानाम् त्वय्यम्बुजाक्षाखिलसत्त्वधाम्नि समाधिनावेशितचेतसो ये त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धिम् स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवार्णवं भीममदभ्रसौहृदाः भवत्पदाम्भोरुहनावमत्र ते निधाय याताः सदनुग्रहो भवान् येन्येरविन्दाक्षविमुक्तमानिनः त्वय्यस्तभावात् अविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यधोनादृतयुष्मदङ्घ्रयः तथा न ते माधव तावकाः क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भयाः विनायकानीकपमूर्धसु प्रभो सत्त्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोगतपः समाधिभिः तवार्हणं येन जनः समीहते सत्त्वं न चेद्धातरिदं निजं भवेत् विज्ञानमज्ञानभिदापमार्जनम् गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्यामनुमेयवर्त्मनो देवक्रियायाः प्रतियन्त्यथापिः शृण्वन् गृह्णन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचित्तो न भवाय कल्पते दिष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तव जन्मनेशितुः दिष्ट्याङ्कितां त्वत्पदकैः सुशोभनीः द्रक्ष्याम गाम्भ्याञ्च तवानुकम्पिताम् न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधस्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मनि मत्स्याश्वकच्छप नृसिंहवराह हंसराजन्य विप्रविबुधेषु कृतावतारः त्वं पासि नस्त्रिभुवनं च तथाधुनेशा भारं भुवो हरयदुत्तमवन्दनन्ते दिष्ट्याम्बते कुक्षिगतः परः पुमान् अंशेन साक्षात् भगवान् भवायनः मा भूद्भयं भोजपतेर्मुमूर्षोः गोप्ता यदूनां भविता तवात्मजः इत्यभिष्टूय पुरुषं यद्रूपमनिदं यथा ब्रह्मेशानौ पुरोधाय देवाः प्रतिययुर्दिवम् स्वस्ति श्रीगर्भस्तुतिः श्रीकृष्णार्पणमस्तु।